तुलसी गीता। श्रीभगवानुवाच। प्राग्दत्वार्घन्ततोऽभ्यर्च्य गन्धपुष्पाक्षतादिना स्तुत्वा भगवतीं तां च प्रणमेत् दण्डवद्भुवि। श्रियं श्रिये श्रियावासे नित्यं श्रीधवसत्रते भक्त्या दत्तं मया देवी अर्घं गृह्ण नमोऽस्तु ते। निर्मिता त्वं पुरा देवैरर्चिता त्वं सुरासुरैः तुलसी हर मे पापं पूजां गृह्ण नो नमोऽस्तु ते। महाप्रसाद जननी आधिव्याधिविनाशिनी सर्वसौभाग्यदे देवी तुलसी त्वां नमोऽस्तु ते। अभी यही वो पहले वाला श्लोक। या दृष्टा निखिलांस संघशमना स्पृष्टा वपुः पावना रोगाणामभिवन्दिता निरसनी सिक्तान्तकत्रासिनी प्रत्यासक्तिविधायिनी भगवतः कृष्णस्य संरोपिता न्यस्ता तच्चरणे विमुक्तिफलदा तस्यै तुलस्यै नमः। भगवत्यास्तुलस्यास्तु महात्म्यामृतस् अनुष्टुप् छंद। भगवत्यास्तुलस्यास्तु माहात्म्यामृतसागरे लोभात् कूर्ददितुमिच्छामि शूद्रस्तत्क्षम्यतां त्वया। श्रवणाद्वादशी योगे शालग्रामशिलार्चने यत्फलं संगमे प्रोक्तं तुलसी पूजनेन तत् धात्रीफलेन यत्पुण्यै जयन्त्या समुपोषणे तत्फलं लभते मर्त्यास्तुलसी पूजनेन तत्। यत्फलं प्रयागस्नाने काश्यां प्राणविमोक्षणे तत्फलं विहितं देवैस्तुलसी पूजनेन तत्। चतुर्णामपि वर्णानामाश्रमाणा विशेषतः स्त्रीणां च पुरुषाणां च पूजितेष्टं ददाति च। तुलसी रोपिता सिक्ता दृष्टा स्पृष्टा च पावयेत् आराधिता प्रयत्नेन सर्वकामफलप्रदा। प्रदक्षिणं भ्रमित्वा ये नमस्कुर्वन्ति नित्यशः न तेषां दुरितं किञ्चित् दक्षिणमवशिष्यते। पूज्यमाना च तुलसी यस्य वेश्मनि तिष्ठति तस्य सर्वाणि श्रेयांसि वर्धन्ते हरः सदा। पक्षे पक्षे च द्वादश्यां सम्प्राप्ते तु हरेर्दिने ब्रह्मादयोऽपि कुर्वन्ति तुलसीवनपूजनम्। अनन्यमानसा नित्यं तुलसीं स्तौति यो जनः। पितृदेव मनुष्याणां प्रियो भवति सर्वदा। रतिं करोमि नान्यत्र तुलसी काननं विना। सत्यं ब्रवीमि ते सत्ये कलिकाले मम प्रिये। हित्वा तीर्थसहस्राणि सर्वान्नपि शिलोच्चयान्। तुलसी कानने नित्यं कलौ तिष्ठामि भामिनी। न धात्र सफला यत्र न विष्णुस्तुलसी वनम्। तत्श्मशानसमं स्थानं सन्ति यत्र न वैष्णवाः। तुलसीगन्धमादाय यत्र गच्छति मारुतः। दिशो दश च पूता स्युर्भूतग्रामाश्च चतुर्दशः। तुलसीवनसम्भूता छाया पतति यत्र वै। तत्र श्राद्धं प्रदातव्यं पितॄणां तृप्तिहेतवे। तुलसी पूजिता नित्यं सेविता रोपिता शुभा। स्नापिता तुलसी यैस्तु ते वसन्ति ममालये। सर्वपापहरं सर्वकामदं तुलसीवनं। न पश्यति समं सत्ये तुलसी वनरोपणात्। तुलस्यलङ्कृता ये वै तुलसीवनपूजकाः। तुलसी स्थापका ये च ते त्याज्यायं किङ्करैः। दर्शनं नर्मदायास्तु गङ्गा स्नानं कलौ युगे। तुलसीदलसंस्पर्शः सममेतत्त्रयं स्मृतम्। दारिद्र्यदुःखरोगार्तिपापानि सुबहून्यपि हरते तुलसी क्षेत्रं रोगान्निव हरीतकी। तुलसी कानने यस्तु मुहूर्तमपि विश्रमेत्। जन्मकोटिकृतात् पापात् मुच्यते नात्र संशयः। नित्यं तुलसीकारण्ये तिष्ठामि स्पृहया युतः। अपि मे क्षतपत्रैकं कश्चिद्धन्योऽर्पयेदिति। तुलसी नाम यो ब्रूयात् त्रिकालं वदने नरः। विवर्णवदनो भूत्वा तल् तल्लिपि मार्जयेद्यम् मह मार्जयेद्यमः। शुक्लपक्षे यदा देवी तृतीया बन्धुसंयुता। श्रवणया च संयुक्ता तुलसी पुण्यदा तदा। इति श्री तुलसी गीता सम्पन्नम्।